शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये ज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुस्साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। नूतनजलधररुचये गोपवधूटीदुकूलचोराय तस्मै कृष्णाय नमः। संसारमहीरुहस्य बीजाय चूडामणीकृतविधिर्वरयीकृतवासुभिः भवो भवतु भव्याय लीलाताण्डवपण्डितः। लक्ष्मीपादयुगं प्रणम्य पितरं श्रीबालकृष्णाभिधं भारद्वाजकुलां बुधौ विधुमिव श्रीगौरवास्याम्बुजात् ज्ञात्वा शेषमितं वितेन वचसा सिद्धान्तमुक्तावलीगूढार्थां स्तनुते यथामति महादेवः परेषां मुदे। तर्हि इदानीम् अवशिष्टः यः भागः तत्र आसक्तिस्थले एव किं सर्वत्र पदाध्याहारः कर्तव्यः उत कथञ्चिदुपस्थित पदार्थस्यापि शाब्दबोधे भानं सम्भवति। तत्र आदौ पूर्वपक्षः अस्ति। अवान्तरवाक्यार्थबोधपूर्वकमहावाक्यार्थबोधे अवान्तरवाक्यार्थस्मरणमेव कारणं न तु समूहालम्बनस्मृतिः। तत्र तर्हि समूहालम्बनात्मिका पदजन्यपदार्थोपस्थितिः इति नापेक्षते, अवान्तरवाक्यार्थबोधः एव सम्भवति। तदेव द्वारतया कार्यं करोति। नहि शाब्दबोधे पदजन्यपदार्थोपस्थितिः कारणं लाघवेन पदार्थोपस्थितेरेव हेतुत्वात्। तर्हि अत्र पदज्ञानजन्यपदार्थोपस्थितिः इति पदज्ञानजन्यत्वविशिष्टपदार्थोपस्थितेः कारणत्वं नास्ति, केवलं पदार्थोपस्थितेः कारणत्वं। लाघवं किमर्थं? पदजन्यत्वनिवेशने शरीरकृतं गौरवमस्ति, अतः तद् नास्ति। अत एव द्वारमित्यादौ न विधेहि इति पदाध्याहारः किन्तु अर्थाध्याहारः एवेति प्राभाकर्तुं दूषयति। द्वारमित्यत्र तर्हि विधेहि इति अर्थाध्याहारः एव, न तु शब्दाध्याहारः इति। इदं तु बोध्यम् इति। पदजन्येति विधेहि इति पदस्य ज्ञानादेव बोधः न तु विधानादिरूप अर्थज्ञानात्। किमर्थं? पदजन्यपदार्थोपस्थितेः शाब्दबोधे हेतुत्वात्। पदार्थोपस्थितिमात्रस्य यदि हेतुत्वं स्वीक्रियते प्रत्यक्षादिना उपस्थितस्यापि शाब्दबोधापत्तिरिति भावः। यदि पदजन्यपदार्थोपस्थितिः इति न निवेश्यते तर्हि यथा कथञ्चिदुपस्थितानां पदार्थानामपि शाब्दबोधे भानं स्यात्। तर्हि प्रत्यक्षादिना उपस्थितस्यापि पदार्थस्य शाब्दबोधे भानं स्यात्। तर्हि तस्य शाब्दत्वं किं नाम इति नैव स्यात्। ननु प्रत्यक्षोपस्थितकलशपटादेः शाब्दबोधाभावः तात्पर्याभावात् तत्सत्त्वे तु उष्टापत्तिः, नाम तात्पर्यज्ञानमपि कारणं। तर्हि यदि तात्पर्यमस्ति, वक्तुरिच्छा अस्ति, तर्हि प्रत्यक्षादिना उपस्थितस्यापि शाब्दबोधे भानं सम्भवति। तात्पर्यज्ञानं तत्र नियामकम्। अत्र तु यत्र तु तात्पर्यज्ञानं नास्ति तत्र तु न भवति, किन्तु तात्पर्यं तु अस्ति चेत् भवति इति स्वीक्रियते। अतः पदज्ञानजन्यपदार्थोपस्थितेरेव कारणत्वम् इति मास्तु। तात्पर्यसत्त्वे कथञ्चिदुपस्थितस्यापि पदार्थस्य शाब्दबोधे भानं भवतु, क्लेशः नास्ति इति इत्यतः किञ्चेति इति चेत् इति यद्युच्येत पदजन्यपदार्थोपस्थितेरेव शाब्दबोधे भानं नापेक्षते। किमर्थं? या आपत्तिरुक्ता कथञ्चिदुपस्थितस्यापि प्रत्यक्षादिना उपस्थितस्यापि पदार्थस्य शाब्दबोधे भानापत्तिः इति चेत् सा आपत्तिस्तावत् तात्पर्यज्ञानस्य कारणत्वस्वीकारेणैव वारयितुं शक्यते। तात्पर्यसत्त्वे भवतु प्रत्यक्षादिना उपस्थितस्यापि पदार्थस्य शाब्दबोधे भानं भवतु, अतः क्लेशः नास्ति इति यद्युच्येत तर्हि किञ्च इत्यनेन अन्यः उच्यते। किञ्च क्रियाकर्मपदानां तेन तेनैव रूपेण आकाङ्क्षितत्वात्। नाम द्वारं कर्मत्वं पिधानं कृतिः इति वाक्यात् द्वारकर्मकपिधानान्वयबोधा अनुदयात् द्वारं पिधेहि इति आनुपूर्वीरूप आकाङ्क्षाज्ञानहेतुत्वस्य अवश्यं वाच्यतया तादृश आकाङ्क्षाज्ञानार्थं पिधेहि इति पदाध्याहारः आवश्यकः इति भावः। अत्र किमुच्यते? तावता न पदजन्यपदार्थोपस्थितेः इति किमर्थम् इत्यस्य अभिप्रायः कः इत्युक्तौ साकाङ्क्षितपदज्ञानजन्यपदार्थोपस्थितेरेव कारणत्वमिति वक्तव्यम्। आकाङ्क्षा नाम का इत्युक्तौ अन्त्यतो गत्वा आनुपूर्व्यां पर्यवस्यति। तर्हि द्वारं कर्मत्वं पिधानं कृतिः इत्यस्मात् न जायते शाब्दबोधः, परं द्वारं पिधेहि इत्यस्मात् जायते शाब्दबोधः। इत्यत्र कथं नियामकत्वं, कथं नियमः क्रियते इति चेत् द्वारं पिधेहि इत्यत्र आनुपूर्वी विशिष्ट
साकाङ्क्षितं पदं नाम तत्र किम् इत्युक्तौ द्वारं पिधेहि इति द्वार अम्पद द्वारपदोत्तर अम्पदोत्तर पिधान धातूत्र कृति वाचक नाम तत्र सर्व आनुपूर्वीया अस्ति द्वारं पिधेहि इति या आनुपूर्वी अस्ति तस्य कारणत्वं तद् अस्ति इत्यतः एव द्वारं पिधेहि इत्यस्मादेव शाब्दबोधः एतादृशी च आकाङ्क्षा द्वारं कर्मत्वमानेनं कृतिः इत्यत्र नास्ति पिधानं कृतिः इत्यत्र नास्ति इत्यतः ततः न जायते इति नियमः कर्तव्यः तर्हि अन्ततो गत्वा आकाङ्क्षा तत्र अपेक्षते आकाङ्क्षा च पदघटिता अतः पिधेहि इति पदाध्याहारं विना सा आकाङ्क्षा नैव सम्भवति इत्यतः तत्र किं पदाध्याहारः अपेक्षितः इति ननु द्वारकर्मकपिधानानुकूलकृतिबोधे आनुपूर्वी विशेषस्य द्वारपदोत्तर अम्पदरूपस्य विधेहि इत्याकारकस्य वा ज्ञानं कारणम् अतो न द्वारं कर्मत्वं विधानं कृतरित्यस्मात् शाब्दबोधापत्तिः तथा च द्वारमित्युक्ते विधेहि इति पदस्य न अध्याहारः नाम इदानीम् अत्र अत्र किमुच्यते पुनस्तदेव अयं वर्णयति यत् द्वारकर्मकपिधानानुकूलकृतिविषयकबोधे आनुपूर्वी विशेषरूपस्य द्वारपदोत्तर अम्पदरूपस्य वा पिधेहि इत्याकारकस्य वा ज्ञानं कारणम् अतो न द्वारं कर्मत्वं प्रधानं कृतिः इत्यस्मात् शाब्दबोधापत्तिः नाम अत्र किमुच्यते अत्र पुनः पूर्वपक्षी कथं भवति इत्युक्तौ वदति इत्युक्तौ विचारः कः कृतः त्वया पूर्वं नाम मीमांसकस्य अभिप्रायः कः इत्युक्तौ द्वारं कर्मत्वं प्रधानं कृतिः इत्यत्र कुतः शाब्दबोधो न जायते इत्युक्तौ तत्र भवतु द्वारं पिधेहि इति आनुपूर्वी नाम द्वारं पिधेहि इति आनुपूर्वी नास्ति इत्यतः आनुपूर्वी विषयकज्ञानं नास्ति इत्यतः तत्र शाब्दबोधो न जायते इति भवतु परं तत्स्थलं भिन्नम् अत्र तु द्वारम् इत्यत्र खलु चिन्त्यते अत्र तु कुतः न शाब्दबोधो जायते इति तत् दृष्टान्तेन अत्र उपपादयितुं नैव शक्यते तत्र तादृशी आकाङ्क्षा भवतु नाम तात्पर्यमस्ति चेत् शाब्दबोधस्तु प्रत्यक्षादिना उपस्थितस्यापि पदार्थस्य शाब्दबोधे भानं भवतु तावता पूर्वोक्तापत्तिः अत्र नास्ति नाम उभयोः स्थलयोः मध्ये किं वैलक्षण्यमस्ति तदिदं च समानं न भवितुम् अर्हति तथा च द्वारमित्युक्ते पिधेहि इति पदस्य न अध्याहारः न च तादृशानुपूर्व्याः परस्परं व्यभिचारः अन्वय किम् अव्यवहितोत्तरत्वस्य कार्यतावच्छेदके निवेशात् तर्हि यदि आनुपूर्व्याः परस्परं व्यभिचारः स्यात् तर्हि द्वारं पिधेहि इति यत्र आनुपूर्वी ज्ञानं नास्ति तत्रापि द्वारकर्मकपिधानानुकूलकृतविषयकबोधो जायते तर्हि तत्र व्यभिचारः स्यात् कारणाभावेपि कार्योत्पत्त्या व्यभिचारः स्यात् इति चेत् तथा न एतादृश किम् आनुपूर्वी विषयकज्ञान अव्यवहितोत्तरत्व विशिष्टशाब्दबोधे एतादृश आनुपूर्वी ज्ञानस्य कारणत्वम् नाम यत्र तु द्वारं पिधेहि इति अस्ति पदम् अस्ति वाक्यं
तत्र यत्र शाब्दबोधो जायते इदानीं सर्वत्र कथं भवति यत्र एतादृशरीत्या व्यभिचारादिकं भवति एकं तत्र एकः उपायः भवति अव्यवहितोत्तरत्वं कार्ये निवेश्यते एतादृशकारणाव्यवहितोत्तरकार्ये एतादृशं कारणम् इदं कारणं भवति एतदव्यवहितोत्तरत्वविशिष्टकार्ये इदं कारणम् इति यदा क्रियते तथा किं भवति कार्ये एव कारणं कारणाव्यवहितोत्तरत्वमपि प्रविशति कार्यतावच्छेदककोटो एव तर्हि किं भवति द्वारं पिधेहि इत्यानुपूर्वी ज्ञान अव्यवहितोत्तरत्व विशिष्ट द्वारकर्मक पिधानानुकूलकृत विषयक शाब्दबोधे द्वारं पिधेहि इति आनुपूर्वी विषयक ज्ञानस्य कारणत्वम् यत्र तु द्वारम् इत्येतावतैव अस्ति प्रत्यक्षादिना उपस्थितः पिधेहि पदार्थः पिधानपदार्थः तत्र द्वारम् इत्येतावन्मात्र विषयक आनुपूर्वी विषयक ज्ञान अव्यवहितोत्तरत्व विशिष्ट द्वारकर्मक पिधानानुकूल कृत विषयक शाब्दबोधे द्वारम् इत्येतावत् ज्ञानस्यैव कारणत्वं भवतु नाम कार्यभेदेन तत्र तत्र कारणं भिद्यतां तावता एव व्यभिचारः वार्यते अवगतम् तर्हि किमस्ति प्रत्यक्षादिना यत्र पिधानपदार्थः उपस्थितः तत्र केवलं द्वारम् इति आनुपूर्वविज्ञानस्य कारणत्वं भवति किमर्थं तात्पर्यसत्त्वे शाब्दबोधः भवति इत्यभिप्रायः खलु अतः शाब्दबोधस्तु जायते अतः द्वारं तत्र तावन्मात्रं तत्रैव तस्मिन्नेव कार्यविशेषे इदं कारणं भवति इति निवेशनेनैव एतादृशव्यभिचारः वार्यते इत्यतः पदाध्याहारः मास्तु अव्यवहितोत्तरत्वं नाम तदेव न च यत्र द्वारं पिधानं कृतिरिति द्वारं कर्मत्वं विधेहि इति चोक्तं तत्रापि द्वारकर्मपिधानानुकूलकृतेः शाब्दबोधापत्तिरिति वाच्यम् इष्टापत्तेः प्रत्यक्षान अनुमानादिना उपस्थितस्य इव निराकांक्षपदेन उपस्थितस्यापि बोधे बाधकाभावात् तर्हि एते किं वदन्ति भवतु यदि एवं रीत्या कार्यकारणभावः उच्यते तर्हि यथा वा पिधेहि इति पदं नास्ति द्वारमित्येतावदेव अस्ति तात्पर्यवशाच्च पिधेहि इति पदार्थस्य उपस्थितिर्भवति शाब्दबोधश्च भवति इति यद् उक्त्वा अव्यवहितोत्तरत्वादिकं निवेश्य यदि कार्यकारणभावः यदि उपस्थाप्यते तर्हि तावता किमर्थं द्वारं पिधानं कृतिः द्वारं कर्मत्वं पिधेहि इत्यत्रापि निराकाङ्क्षितपदस्थलेपि शाब्दबोधो भवतु निराकांक्षितस्थले शाब्दबोधः कथं संभाव्यते सर्वत्र तात्पर्यमस्ति द्वारं पिधानं कृतिः इत्यत्र वा भवतु द्वारं कर्मत्वं पिधेहि इत्यत्र वा भवतु तात्पर्यमस्ति इत्यतः द्वारकर्मकत्वं पिधानानुकूलकृतिः इति उपस्थितं भवति तत्तदव्यवहितोत्तरत्वं कार्ये निवेश्यताम् सर्वत्र तर्हि कार्यविशेषेणैव तत्र कार्यकारणभावस्य उपपत्तौ तत्र पुनः इदं नापेक्षते विविचारादिकं तु इदानीं नास्ति इष्टापत्तेः इष्ट इष्यते किमर्थं प्रत्यक्षादिना उपस्थितस्य इव निराकाङ्क्षितपदेन उपस्थितस्यापि तात्पर्ये बाधकाभावात् यथा प्रत्यक्षादिना उपस्थितं शाब्दबोधे भासते तदा एव निराकाङ्क्षितपदैः उपस्थितः अपि पदार्थः शाब्दबोधे भासतां तेन कः क्लेशः इति चेत् तथा न पुष्पेभ्यः इत्यादौ स्पृहेति इत्यादि पदाध्याहारं विना चतुर्थ्यनुपपत्तेः तत्र किमुच्यते पुष्पेभ्यः नाम क्रुधद्रुहेर्ष्यासूयार्थानां यं प्रतिकोपः इति एकं सूत्रम् अनन्तरं स्पृहेरीप्सितस्य इति सूत्रं सूत्रद्वयं नाम स्पृहयतेर्धातोः ईप्सित पदार्थस्य चतुर्थी संप्रदानत्वसंज्ञा भवति तेन संप्रदाने चतुर्थी भवति इति तर्हि पुष्पेभ्यः इत्येतावन्मात्रमस्ति यदि तत्र स्पृहयति इति किं पदाध्याहारः न स्यात् चतुर्थी एव नोपपद्यते किमर्थं तत्र द्वितीया स्यात् वाञ्छति इच्छति इति यदि इत्यदि अन्यः धातुः स्पृहधात्वपेक्षया अन्यः धातुः यदि स्वीक्रियते तर्हि किं भवति तत्र च संप्रदानत्वसंज्ञा एव नैव स्यात् तत्र तु द्वितीया भवति कर्मत्वात् किमर्थं सविषयक
पदार्थबोधक धात्वव्यवहितोत्तरं धातूनां तत्र द्वितीयैव स्यात् विषयत्वे तत्र द्वितीयैव स्यात् एवमेव क्रुधद्रुहेर्ष्यासूयार्थानां यं प्रतिकोपः इत्यत्र अपि किं गोभ्यः क्रुध्यति नाम गां क्रुध्यति इत्यस्मिन् अर्थे तत्र चतुर्थी भवति किमर्थं यं प्रतिकोपः तस्य पदार्थस्य सम्प्रदानत्वसंज्ञा अनेन विधीयते सूत्रेण इति कृत्वा तत्र चतुर्थी स्यात् तर्हि इदं सर्वमपि धातुविषये नाम अर्थं पुरस्कृत्य एतादृश कारकत्वं तत्र नास्ति शब्दं पुरस्कृत्य तत्र कारकविशेषः निर्णीयते तर्हि धातूनां तत्र धातूनां नाम न केवलम् अर्थस्य तत्र किं प्रामुख्यमस्ति नियामकत्वमस्ति परं शब्दस्य तत्र नियामकत्वम् स्पृहेति इत्यादिना क्रुध्यति दृह्यति असूयति ईर्ष्यति इत्यादि परिग्रहः तदेव कृधद्रुह ईर्ष्या असूयार्थानां यं प्रतिकोपः इति सूत्रं तत्र यं प्रतिकोपः तस्य सम्प्रदानसंज्ञा विधानम् अस्ति तर्हि तत्रापि एतेषां धातूनां सम्बन्धः एव भवति अन्यथा तत्र किम् इदमेव न स्यात् चतुर्थी एव न स्यात् अतः पदाध्याहारः अत्यन्तम् आवश्यकः इति चतुर्थ्यनुपपत्तेः कर्मत्वार्थकचतुर्थ्याः स्पृहेति योगे एव अनुशासनेन बोधनादिति भावः किं स्पृहेरीप्सितस्य इति तत्र किन्तु अत्र इदं किञ्चित् एवम् उक्त्वापि दिनकर्याम् उच्यते खलु तत्र तत्र दिनकर्यां ये विशेष नाम नव्यमतम् इति वा यद्यद् भवति तद् अत्यन्तं नूतनम् अथवा विपरीतं भवति किन्तु इदं स्मृतिपथं न गच्छति न आरोहति इदं किं यथा इदानीम् एतावत्पर्यन्तम् इदं सर्वम् उक्त्वा अत्रेदं चिन्त्यम् इत्यनेन किमुच्यते अस्त्वेवं रीत्या क्वचित् पदाध्याहारः तावतापि तज्जन्योपस्थितित्वेन न शाब्दबोधहेतुत्वं लाघवेन पदार्थोपस्थितित्वस्यैव जनकतावच्छेदकत्वात् अस्त्वेवं रीत्या नाम यत्र यत्र पदमाश्रित्य किं पदमाश्रित्य नियमनमस्ति विभक्तिनियमनमस्ति पुष्पेभ्यः स्पृहेति किं कृधद्रुहेर्ष्यासूयार्थानां तादृशस्थलेषु भवतु पदाध्याहारं विना साधुत्वं न सम्भवति चतुर्थ्यादि उपपत्तिः न सम्भवति इत्यतः कर्मत्वार्थे चतुर्थी इत्यादिकं भवतु किन्तु यत्र तथा नास्ति क्लेशः कः कथञ्चित् उपस्थितस्य पदार्थस्य शाब्दबोधे भानं भवतु किमर्थं लाघवपक्षपातिनः खलु तर्हि पदजन्यपदार्थोपस्थितित्वेन सर्वत्र कारणत्वापेक्षया पदार्थोपस्थितित्वेनैव कारणत्वं भवतु विशेषस्थलेषु तत्र तत्र पदजन्यपदार्थोपस्थितित्वेन अतः सर्वत्र एवं रूपेणैव कर्तव्यम् इति नियमः नास्ति तथा च द्वारमित्यादौ कथञ्चिदुपस्थितस्य विधानादेः बोधे बाधकाभावात् अर्थाध्याहारपक्षः एव उचितः इति अस्य पुनः रामरुद्रिं पश्यतु पुनः प्रतिप्रसवः किमिति तथा च द्वारमित्यादौ लाघवेन शाब्दबोधमात्रं प्रत्येव पदार्थोपस्थितित्वेन हेतुत्वावधारणात् इदमत्र चिन्त्यम् इति पश्यतु पिधानं कुर्विति शब्दप्रयोगे द्वारमिति द्वितीयापि न साधु किमर्थं कर्तृकर्मणोः कृति इत्यनेन तत्र कृति इत्यनेन षष्ठ्या द्वितीया बाधनात् यदि पिधेहि इत्युक्तं तर्हि द्वारमिति साधुर्भवति पिधानं कुरु इत्युक्तं चेत् द्वारस्य इति भवेत् पिधानं कुरु इत्युक्तं तर्हि प्रश्नः कः कस्य किम् इति न तर्हि अत्रापि किं भवति विभक्तिविशेषः तत्रापि अस्ति सर्वत्र कथञ्चित् उपस्थितस्य इति वक्तुं न शक्यते पिधानं कुरुरिति शाब्दप्रयोगे द्वारमिति द्वितीयापि न साधुः कर्तृकर्मणोः कृति इत्यनेन षष्ठ्या द्वितीया बाधनात् तथा च पुष्पेभ्यः इत्यादाविव द्वारमित्यत्रापि द्वितीया साधुत्वोपपत्तये पिधेहि इति पदाध्याहारः आवश्यकः द्वारमित्युक्तं चेत् पिधेहि इत्येव स्यात् पिधानं कुरु इति न स्यात् तर्हि तत्रापि शब्दविशेषस्यैव अपेक्षा
वर्तते यथा कथञ्चित् उपस्थितस्य इति वक्तुं न शक्यते इति कृत्वा पुनः मुक्तावल्यां तु पदाध्याहारपक्षः समर्थितः दिनकर्यां पुनः अर्थाध्याहारः एव भवतु इत्युक्तं रामरुद्र्यां पुनः नास्ति तदेव अपेक्षते इति पुनः तत् भवति तर्हि अनेन आसक्तेः